अथ चतुर्थप्रकरणं जनक उवाच हन्तात्मज्ञानस्य धीरस्य खेलतो भोगलीलया नहि संसारबाहिकैर्मूढैः सह समानता यत्पदं प्रेक्षवो दीनः सक्राद्यः सर्वदेवदः अहो तत्र स्थितो योगी न हर्षमुपगच्छति तज्ज्ञस्य पुण्यपापाभ्यां स्पर्शो ह्यन्तर्न जायते न ह्याकाशस्य धूमेन दृश्यमानापि सङ्गतिः आत्मवेदं जगत् सर्वं ज्ञातं येन महात्मना यदृच्छया वर्तमानं त्वं निषेद्धुं शमेतकः आब्रह्मस्तं पर्यन्ते भूतग्रामे चतुर्विधे विज्ञस्यैव हि सामर्थ्यमिच्छानिच्छा विवर्जने आत्मानमद्वयं कश्चित् जानाति जगदीश्वरं यद्वेत्ति तत्स कुरुते न भयं तस्य कुत्रचित् अष्टावक्र उवाच न ते सङ्गोष्ठी केनापि किं शुद्धस्त्यक्तुमिच्छसि सङ्घातविलयं कुर्वन्नेवमेव लयं व्रज उदेति भवतो विश्वं अथ चतुर्थ प्रकरणं फेरि चौथो प्रकरणलाई फेरि दोहोऱ्याउँ थोरै श्लोकसम्म जनक उवाच हन्तात्मज्ञानस्य धीरस्य खेलतो भोगलीलया नहि संसारबाहिकैर्मूढैः सह समानता यत्पदं प्रेक्षको दीनः सक्राद्यः सर्वदेवतः अहो तत्र स्थितो योगी न हर्षमुपगच्छति तज्ज्ञस्य पुण्यपापाभ्यां स्पर्शो ह्यन्तर्न जायते न ह्याकाशस्य धूमेन दृश्यमानापि सङ्गतिः आत्मवेदं जगत् सर्वं ज्ञातं येन महात्मना यदृच्छया वर्तमानं तं निषेद्धुं क्षमेतकः आब्रह्मस्तं पर्यन्ते भूतग्रामे चतुर्विधे विज्ञस्यैव हि सामर्थ्यमिच्छानिच्छा विवर्जने आत्मानमद्वयं कश्चित् जानाति जगदीश्वरं यद्वेत्ति तत्स कुरुते न भयं तस्य कुत्रचित् इति चतुर्थप्रकरणम्।